केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। ह्यः अस्माभिः भ्रान्तिमान् उत्प्रेक्षा अनयोः भेदः दृष्टः। इदानीम् उत्प्रेक्षा सन्देहयोः कः भेदः इति पश्यामः। सन्देहे तु समकक्षतया कोटिद्वयस्य प्रतीतिः भवति। इह तु उत्कटा सम्भाव्यभूता एका कोटिः। सन्देहे तु नाम सन्देहालङ्कारे तु समकक्षतया तुल्यस्वरूपत्वेन कोटिद्वयस्य विषयद्वितयस्य उत्कटा निश्चितप्राया सम्भाव्यभूता सम्भवनीयत्वेन ज्ञायमाना एका कोटिः नाम एकः एव विषयः भवति। तथैव उत्प्रेक्षा अतिशयोक्त्यलङ्कारयोः अपि कश्चन भेदः भवति। अतिशयोक्तौ विषयिणः प्रतीतस्य पर्यवसाने असत्यता प्रतीयते, इह तु प्रतीतिकाले एव इति भेदः। अतिशयोक्तौ अतिशयोक्त्यलङ्कारे प्रतीतस्य सत्यतया ज्ञातस्य विषयिणः उपमानस्य पर्यवसाने शाब्दबोधानन्तरं प्रतीयते ज्ञायते। इह तु उत्प्रेक्षायां तु प्रतीतिकाल एव ज्ञानकाल एव विषयिणो असत्यता प्रतीयते इति सम्बन्धः। भेदः प्रकारः। अलङ्कारसर्वस्वकारस्य रुय्यकस्य मतं दूषयितुं तस्य उदाहरणं प्रस्तौति विश्वनाथः। रञ्जितानु विविधास्तरुशैला नामितं तु गगनं स्थगितं नु पूरितानु विषमेषु धरित्री संहृतानु ककुभस्तिमिरेण। किरातार्जुनीये नवमसर्गस्थम् अन्धकारवर्णनपरकम् इदं पद्यं। तिमिरेण अन्धकारेण विविधाः अनेकप्रकाराः तरुशैलाः वृक्षपर्वताः रञ्जितानु स्वतुल्य वर्णतामापादितः किं नो चेत् कथमेषां नीलता इति भावः। गगनम् आकाशं नामितं भूतले प्रह्वीकृतं स्थगितं नु संहृतं किं तथा धरित्री पृथिवी विषमेषु निम्नोन्नतेषु पूरितानु समीकृता किं ककुभः नाम दिशः संहृताः नु लिप्ताः किम् अन्यथा कथं न दृश्यन्ते इति। अस्मिन् पद्ये तर्वादौ रञ्जनादिरूपेण सन्दिह्यते इति अत्र सन्देहालङ्कारः वर्तते इति रुय्यकः अभिप्रैति। परन्तु तत् समीचीनं न। यतः एकविषये समानबलतया अनेककोटिस्फुरणस्यैव सन्देहत्वात्। इह तु तर्वादिव्याप्तेः प्रतिसम्बन्धिभेदः व्यापनादेः निगरणेन रञ्जनादेः स्फुरणं च। एकविषये एकस्थले अनेककोटिस्फुरणस्यैव अनेकपक्षकज्ञानस्यैव तर्वादिव्याप्तेः तिमिरकर्तृकतरुप्रभृतिव्यापनस्य प्रतिसम्बन्धिभेदः प्रत्येकतर्वादिसम्बन्धिपदार्थभिन्नत्वं व्यापनादेः निगरणेन अधःकरणेन अकथनेन स्फुरणं ज्ञानम्। अतश्च अत्र सन्देहालङ्कारः नास्ति, किन्तु उत्प्रेक्षालङ्कार एव। अत्र इतोपि अनेकेषां विदुषां मतम् उपन्यस्यति। अन्ये तु अनेकत्वनिर्धारणरूपविच्छित्याश्रयत्वेन एककोट्यधिकेऽपि भिन्नोऽयं सन्देहप्रकारः इति वदन्ति स्म। अन्ये नाम एकदेशिनः अनेकत्वात् अनेकत्वेन रञ्जन नमन स्थगन पूरण संहरण इति निर्धारणरूपा ज्ञानरूपा या विच्छित्तिः चमत्कारिता तस्या आश्रयत्वेन आधारत्वेन नाम कारणत्वेन एककोट्यधिके एकस्यां कोटौ रञ्जनादिपक्षे अधिकोऽपि प्रबलोऽपि भिन्नः सामान्यसन्देहाद् विजातीयः अयं सन्देहालङ्कारः। विश्वनाथः एतदपि निराकरोति। तदपि अयुक्तम्। निगीर्णस्वरूपस्य अन्यतादात्म्यप्रतीतिः सम्भावना तस्याश्च अत्र स्फुटतया सद्भावात् नु शब्देन चैव
शब्दवत् तस्या द्योतनात् उत्प्रेक्षा एव इयं भवितुं युक्ता। अलम् अदृष्टसन्देहप्रकारकल्पनया इति तन्निराकरोति। निगीर्णस्वरूपस्य अधःकृतस्वरूपस्य उपमेयस्य अन्यतादात्म्य प्रतीतिः अन्येन नाम उपमानेन सह तादात्म्य प्रतीतिः अभेदज्ञानं संभावना तस्याः तादृश्याः संभावनायाः अत्र अस्मिन् पद्ये स्फुटतया स्पष्टरूपेण सद्भावात् विद्यमानत्वात् द्योतनात् प्रकाशनात् अदृष्टसन्देहप्रकारकल्पनया अदृष्टः कुत्रापि अनवलोकितः यः सन्देहप्रकारः सन्देहालङ्कारभेदः तस्य कल्पनया अलं पर्याप्तं सन्देहप्रकारकल्पना अनावश्यकी। तथैव भोजराजस्य मतमपि उदाहरणपूर्वकं तिरस्करोति। यदेतच्चन्द्रान्तर्जलदलवलीनां वितनुते तदा चष्टे लोकः शशक इति नो मां प्रति तथा अहं त्विन्दुं मन्ये त्वदरिविरहाक्रान्ततरुणी कटाक्षोल्कापातौ व्रणकिणकलङ्काङ्किततनुं। चन्द्रस्थितकलङ्कस्य आलोकनेन कस्यचिल्लोकस्य कञ्चिद्राजानं प्रति उक्तिः इयं यत् एतत् दृश्यमानं वस्तु चन्द्रस्य इन्दोः अन्तः अभ्यन्तरे जलदलवलीनां मेघखण्डविलासं वितनुते विस्तारयति। लोकः जनसमूहः तत् वस्तु शशकः पशुविशेषः इति आचष्टे ब्रूते मां प्रति तथा न तादृशं ज्ञानं न। अहं पुरस्थो वक्ता तु इन्दुं चन्द्रमसं त्वदरीत्यादि तव नाम भवतः अरीणां शत्रूणां विरहेण आक्रान्ताः नाम आहताः याः तरुण्यः युवतयः तासां कटाक्षाः अपाङ्गदर्शनानि एव या उल्काः ज्वालाकाराः वस्तुविशेषाः तासां पातेन यो व्रणः क्षतं तस्य यः किणः चिह्नं स एव कलङ्कः लाञ्छनं तेन अंकिता चिह्निता तनुः शरीरं यस्य तं तादृशं मन्ये। अस्मिन् पद्ये उक्तरूपायाः निगीर्णस्वरूपस्य अन्यतादात्म्यप्रतीतिः संभावना इति प्रागुक्तायाः संभावनायाः अप्रतीतेः ऊहनमात्रं शशक तादृशकिणकलङ्कयोः उपमेयोपमानभावाभावात् शशकप्रतिषेधेन तादृशकलङ्कस्थापनेऽपि न अपह्नुतेः प्रसङ्गः संभावनायाः अभावाच्च न उत्प्रेक्षायाः प्रसङ्गः इति अत्र तात्पर्यं। किन्तु वितर्काख्यव्यभिचारिभावः कविनिष्ठराजविषयकरतिभावस्य अङ्गम् इति रसवदलङ्कारः अत्र वर्तते इत्येतत् विश्वनाथस्य अभिप्रायः। इदानीं विश्वनाथोक्त उत्प्रेक्षायाः किञ्चित् समीक्षणं कुर्मः। अनेन उत्प्रेक्षालङ्कारस्य अध्ययनेन स्पष्टं ज्ञायते यत् उत्प्रेक्षालङ्कारस्य काव्ये अत्यन्तं महत्त्वपूर्णं स्थानमस्ति। यद्यपि मिथ्याज्ञानं न अङ्गीकार्यं शास्त्रेषु तथापि विशिष्टोद्देशेन प्रयुज्यमानेषु काव्यालङ्कारेषु चमत्कारावहत्वेन कवेः उद्देशनिर्वर्तकत्वेन च तस्यापि उपादेयता भवति। उत् प्र ईक्षा इत्येतेषां योगेन उत्प्रेक्षा शब्दः निष्पन्नः। बलपूर्वकं दर्शनम् उत्कटरूपेण उपमानस्य दर्शनम् इति तस्यार्थः। उत्कटा प्रकृष्टस्य उपमानस्य ईक्षा ज्ञानम् उत्प्रेक्षा तस्य अयमभिप्रायः उच्चकोटिपदार्थस्य संभावना उत्प्रेक्षा इत्युच्यते। उपमानोपमेयोर्मध्ये भेदः स्पष्टतया दृश्यते उपमालङ्कारे। रूपकालङ्कारे तु तयोर्मध्ये अभेदः प्रदर्श्यते, किन्तु उत्प्रेक्षायां तयोः सादृश्यं सम्भाव्यते। सन्देहनिश्चययोर्मध्ये वर्तमाना स्थितिरेव संभावना। मुखं चन्द्रं मन्ये इत्यत्र मुखं दृष्ट्वा चन्द्र इत्येव निश्चयो भवति अत्यन्तसाम्यात्। परन्तु चन्द्रः अत्र कथं भवति इत्यादि विचारेण सन्देहोऽपि वर्तत एव।
एवम् उपमेयम् उपमानत्वेन संभावना उत्प्रेक्षा। सादृश्यमूलकः अभेदप्रधानश्च अयम् अलङ्कारः। अर्थात् अस्मिन् अलङ्कारे उपमेयोपमानयोर्मध्ये साम्यम् अभेदश्च भवतः। कविः उपमेये उपमानत्वं कल्पयन् द्वयोर्मध्ये सादृश्यमेव स्थापयति। अस्मिन् अलङ्कारे उपमेयं गौणम्, उपमानम् उत्कृष्टम् अथवा प्रधानम्। कविः उपमानेन सह उपमेयस्य साम्यं बलपूर्वकं स्थापयति। उपमेये ते सर्वे गुणाः भवेयुः न वा, परन्तु कविः तस्य सम्भावनम् उपमानस्य रूपेणैव करोति। चमत्कार एव अलङ्कारस्य प्राणाः। अतः उत्प्रेक्षालङ्कारे काल्पनिकोपमानस्य वर्णनं भवति। अत्र सम्भावनायाः प्राधान्यम्। उत्प्रेक्षाशब्दः अस्य अर्थस्यैव बोधकः प्रकृतस्य स्थाने अप्रकृतं संस्थाप्य कृतेन वर्णनेन कवेः मनसि वृत्तिः अधिकतया आकृष्टा भवति। सम्भावनस्थितौ पक्षद्वये एकः पक्षः शिथिलः, अपरश्च पक्षः दृढः भवति। यथा उत्प्रेक्षालङ्कारे कविकल्पना उपमानमेव दृढीकरोति, केचन अलङ्कारिकाः उत्प्रेक्षालङ्कारे उपमानं कविकल्पनाप्रसूतमेव भवेत्, तत्रापि सम्भावना एव मुख्यं भवेदिति अभिप्रयन्ति। यत्र कविकल्पितोपमानसत्त्वेपि सम्भावना नास्ति, तत्तु उत्प्रेक्षायाः उदाहरणं न भवति इति वदन्ति। यत्र तु उपमानतावच्छेदकविशिष्टम् उपमानमप्रसिद्धं तत्र उत्प्रेक्षा एव। चक्रवर्ती एवं वदति, यदायम् उपमानांशो लोकतः सिद्धिमृच्छति तदोपमैव येनैव शब्दः सादृश्यवाचकः। यदा पुनरयं लोकादसिद्धः कविकल्पितः तदोत्प्रेक्षैव येनैव शब्दः सम्भावनापरः। उत्प्रेक्षालङ्कारे एकेनैव आधारेण उपमानोपमेयोः द्वयोरपि बोधः भवति। तथापि उपमानम् उत्कृष्टरूपेण प्रतीयते, अतः उपमानस्य प्राधान्यं निर्विवादम्। सम्भावनं च उत्कटकोटिकः सन्देहः। यस्मिन् संशये कोटिद्वयमध्ये एकस्याः कोटेः उत्कटत्वं निश्चितप्रायत्वं स एव संशयः सम्भावनम्। अत्र स्वरूप फल हेतु इत्यादिरूपेण सम्भावनं क्रियते। तथैव उपमेयोपमानौ द्वावपि शब्दतः उच्येते। उत्प्रेक्षायाः सर्वप्रथमं विवेचनं भामहः कृतवान्। अनन्तरमेव सर्वे आचार्याः एनमलङ्कारम् उल्लिखितवन्तः। भामहस्य उत्प्रेक्षालक्षणमेवमस्ति। अविवक्षिता साम्या किञ्चिच्चोपमया सह अतद्गुणक्रियायोगाद् उत्प्रेक्षातिशयान्विता। दण्डिनः मतानुसारं चेतनाचेतनान्यतरप्रकारेण स्वाभाविकगुणक्रियादिभिः अन्यप्रकारेण सम्भावना एव उत्प्रेक्षा। अन्यथैव स्थिता वृत्तिश्चेतनस्येतरस्य वा अन्यथोत्प्रेक्ष्यते यत्र तामुत्प्रेक्षां विदुर्यथा। केचन अलङ्कारिकाः अध्यवसायमेव उत्प्रेक्षामूलमाहुः, परन्तु विश्वनाथादयः अध्यवसायशब्दं न प्रयुञ्जते। सम्भावना इति शब्दं प्रयुज्य तैः उत्प्रेक्षालक्षणं कृतम्। भामहेनोक्ता वस्तूत्प्रेक्षा विश्वनाथेन न उक्ता। तथैव फलोत्प्रेक्षायां सिद्धास्पदा फलोत्प्रेक्षा कैश्चिदुक्तं तेन नोक्ता। गम्योत्प्रेक्षायाः प्रतीयमानोत्प्रेक्षा इति नाम तेन दत्तम्। उत्प्रेक्षायाः भेदनिरूपणे स्ववैदुष्यं विश्वनाथः प्रकटितवान्। न केवलं वाच्यप्रतीयमानयोः उत्प्रेक्षयोः भेदः तेन दर्शितः, परन्तु अलङ्कारान्तरैः युक्तायाः उत्प्रेक्षायाः प्रकारा अपि तेन सोदाहरणं दर्शिताः सन्ति। सन्देहभ्रान्तिमदलङ्कारयोः उत्प्रेक्षया साकं व्यत्यासः दर्शितः। एवं विश्वनाथेन कृतम् उत्प्रेक्षानिरूपणं वैदुष्यपूर्णं वर्तते। अलङ्कारशास्त्रे च तस्य योगदानं बहु वर्तते इति तु निर्विवाद एव। शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनोज्ञ भाषा।